नमस्ते प्रिय प्रेक्षकाः। अत्र श्रीमदा वेदव्यासेन विरचितायाः भगवद्गीतायाः कर्मयोगमिति तृतीय अध्यायात् समुद्धृतः 30तमः श्लोकः अहमत्र पठामि। मयि सर्वाणि कर्माणि सन्न्यस्याध्यात्मचेतसा निराशीर्निर्ममो भूत्वा युध्यस्व विगतज्वरः। अथ श्लोकस्य पदच्छेदः। मयि सर्वाणि कर्माणि सन्न्यस्य अध्यात्मचेतसा निराशीः निर्ममः भूत्वा युध्यस्व विगतज्वरः। अनन्तरं श्लोकस्य अन्वयः। सर्वाणि कर्माणि मयि सन्न्यस्य अध्यात्मचेतसा निराशीः निर्ममः भूत्वा विगतज्वरः युध्यस्व। अथ श्लोकस्य सारांशश्च। भो अर्जुन, त्वं सकलकर्माणि पवित्ररूपेण ईश्वरे समर्प्य आत्मबुद्धः आशारहितः अहङ्काररहितश्च भूत्वा दुःखं विना युद्धाय सज्जो भव। धन्यवादः।